वेल्कम् टु दैवास् दैविकं श्री श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीद्वादशनामभञ्जरस्तोत्रं पुरस्तात् केशवः पातु चक्रीजाबूनदप्रभः पश्चान्नारायणशङ्की नीलजीमूतसन्निभः इन्धीवरदलश्यामो माधवोर्ध्वं गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वीचन्द्रप्रभो महान् उत्तरेऽहलभृद्विष्णुः पद्मकिञ्जल्कसन्निभः आग्नेयामरविन्दाभो मुसलीमधुसूदनः त्रिविक्रमः कट्कपानिर्निरृत्यां ज्वलनप्रभः वायव्यां वामनोवज्री तरुणादित्यधीप्तिमान् ऐशान्यां पुण्डरीकाभश्श्रीधरः पट्टसायुधः विद्युत्प्रभो हृषीकेशो ह्यवाच्यां दिशिमुद्गरी हृत्पद्मे पद्मनाभो मे सहस्रार्कसमप्रभः सर्वायुधस्सर्वशक्तिस्सर्वज्ञस्सर्वतोमुखः इन्द्रगोपकसङ्काशः पाशहस्तोपराजितः सबाह्याभ्यन्तरं देहं व्याप्य दामोदरस्थितः एवं सर्वत्र मच्छिद्रं नामद्वादशपञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदा भयं नास्ति कदा ॐ नम इति श्रीद्वादशनामभञ्जरस्तोत्रम्